भगवते सुदेवाय ॐ श्रीकृष्णपरमात्मने नमः दशकम् इन् दक्षचरितौ चित्रकेतुभाख्यानौ प्राचेतस्तु भगवन्नपरोहि दक्ष त्सेवनं व्यधितसर्गविवृद्धिकाम आविर्बभूविधतदालसदष्टबाहु तस्मै परं दधिधतां च वधूमसि तस्यात्मजास्तु युतमेश पुनः सहस्रम् श्रीनारदस्य वच सा तव मार्गमापु नैकत्र वासमृषये शापम् भक्तोत्तमस्तु ऋषिरनुग्रहमेव मेनी षष्ट्या तदो दौभित्रसूनुरथ तस्य स विश्वरूपस्तोत्रवर्मितम् अजापयदिन्द्रमाचौ देव त्वदीयमहिमा खलु सर्वचैत्र प्राक्षूरसेन विषये किल चित्रकेतु पुत्रा गृहे धृपतिरङ्गिरसप्रभावाद् लब्ध्वैकपुत्रमथतत्र हते सपत्नी शङ्खैरमुख्यदवशस्तव तं नारदस्तु सममङ्गिरसादयालु

तोषाय शेषवपुषो ननुते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभज तस्मै मृणालधवलेन सहस्रश्रेष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्नचिरतोनुतिभिः प्रसन्नो दत्त्वात्मतत्त्वमनुगृह्यति रोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्ष्यम् वर्षाणि हर्षुलमना भुवनेषु काहु सङ्गापयन् गुणगणं तव सुन्दरेभि सङ्गादिरेगरहितो ललितं चार अत्यन्तसङ्गविलयाय भवत् प्रणुन्न नूनं सरूप्यगिरिमाप्यमहत्समाचि, गिरिमाप्य महत्समाची निःशङ्गमङ्गकृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिशेपि वृत्रासुरत्वमुपगम्य सुरेन्द्रयो भक्त्यात्मतत्त्वकथनै समरे विचित्रं शत्रोरपि भ्रममपास्य गतपदं ते त्वत्सेवनेन दितिरिन्द्रवदोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभतैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि न् प्रत्युतेन्द्रसुहृदो मरुदोऽभिलेभे दुष्टाशये शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमा पवनाल हरे गुरुवायरप्पा शरणम् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा